बोले सा काया एषा सर्वा, सा काया एषा सर्व ताम कामयाम एताम सर्वाम, ताम कामयाम एताम सर्व तया कया यया एतया सर्वया, तया कया यया एतया सर्व तस्य कस्य यस्य एतस्यै सर्वस्यै, तस्य कस्य यस्य एतस्यै तस्या कस्या यस्या एतस्या सर्वस्या, तस्या कस्या यस्या एतस्या सर्वस्या, तस्या कस्या यस्या एतस्या सर्वस्या। पंचमी षष्ठी तस्या तस्या कस्या कस्या यस्या यस्या एतस्या एतस्या सर्वस्या सर्वस्या तस्यां कस्यां यस्यां एतस्यां सर्वस्यां, तस्यां कस्यां यस्यां एतस्यां सर्व तस्यां कस्यां यस्यां